नमो नमः। मम नाम सुदेशनादेवी साहू। अहम कल्याचक विक्रम किशोर आदर्श संस्कृत महाविद्यालय व्याकरणाचार्य प्रथम वर्षे पठामि। अद्य मम विषयः वेदाः परिचयः। अहं वेदविषये किञ्चित् कथयामि। संस्कृतवाङ्मये वेदानाम् स्थानं सर्वपरिवर्तते। वेदस्तु धर्मनिरूपणे स्वतन्त्रभावेन प्रमाणम्। स्मृत्या देशस्तु तन्मूलकृतया भूमण्डलेऽस्मिन् उपलब्धेषु विविधभाषागत प्राचीनग्रन्थेषु वेदः सर्वेभ्यः प्राचीनतमः इति सर्वैरेव अङ्गीक्रियते। संहिताविषये संहिता, ब्राह्मण, आरण्यक, उपनिषत् प्रायेण वेदस्य चतुर्विभागाः विद्यन्ते। एतेषु चतुर्षु विभागेषु छन्दबद्धः मन्त्ररूपो वैदिकदेवतास्तुतिपरो वैदिकमहर्षिः साक्षात्कृतो मुख्यविभागः संहिताशब्देन व्यवह्रियते। यथा ऋक्संहिता, यजुर्संहिता, सामसंहिता, अथर्वसंहिताश्चेत् ऋक्संहितायां स्तुति परकमन्त्राणां, यजुर्संहितायां यत् क्रियाणां मन्त्राणां विघ्नविनाशका अभिचारिकमन्त्राणाश्च संग्रहः विद्यते। वेदस्य अर्थः वेदः इति ज्ञानस्य अपर्णा विद्यन्ते ज्ञानस्मिन् इति वेदः यस्मिन् असीमं ज्ञानं वर्तते स वेदः। अपौरुषेयताः वेदाः मानवनिर्मिताः न सन्ति अपितु ऋषीणां तपस्यायाम् ईश्वरस्वरं ज्ञानरूपेण प्रकटिताः सन्ति। वेदाः विभाजन्ते ऋग्वेदः, यजुर्वेदः, सामवेदः, अथर्ववेदः। ऋग्वेदः प्राचीनतमः वेदः यस्मिन् देवानां स्तुतिपराः मन्त्राः सन्ति। यजुर्वेदः यज्ञादीनां विधीनां मन्त्राणां च ज्ञानं। सामवेदः ज्ञानरूपेण मन्त्राः यः उपासनापरो वेदः अस्ति। अथर्ववेदः लौकिकसमस्यायां चिकित्सायाः आयुर्वेदस्य च ज्ञानं। वेदस्य अङ्गानि वेदानां रहस्यं ज्ञातुं षड्वेदाङ्गानि सन्ति। शिक्षा, कल्पः, व्याकरणं, निरुक्तं, छन्दः, ज्योतिषं च। वेदस्य महत्त्वं वेदखिलधर्ममूलं भारतीयसंस्कृतिः दर्शनं धर्मश्च वेदेषु आधारितो स्तः। वेदस्य लक्षणं प्रमाणं च अतिप्राचीनकालतः भारतीयजनां निकषा वेदः अपौरुषेयः ईश्वरेण शोषितः षष्ठधर्मग्रन्थः इत्यादि रूपेण परमश्रद्धया सह स्वीक्रियते। महर्षिः जैमिनिः पूर्वमीमांसाग्रन्थे वेदस्थितत्वे प्रमाणे सपक्षं विपक्षमतं च संयुक्तिकमलिखितवान्। संक्षेपेण वेदाः भारतीयसंस्कृतेः ज्ञानकोशः सन्ति। येन केवलं ज्ञानं ददाति अपितु आदर्शजीवनस्य मार्गदर्शनं कुर्वन्ति। नमो नमः।